श्रीमात्रे नमः, श्रीललिताम्बिकायै नमः। वेलकम टू माय चैनल सखी द वर्सटाइल। सौंदर्य लहरी। श्री आदिशंकराचार्य विरचित सौंदर्य लहरी प्रथम भाग आनंद लहरी 31 నుండి 41 శ్లోకాలు। చతుష్షష్టాయ తంత్రై సకలమతి సంధాయ భువనం స్థితస్తత్ సిద్ధి ప్రసవ పరతంత్రై పశుపతిః పునస్త్వన్ నిర్బంధాదఖిల పురుషార్థైక ఘటనా स्वतंत्रं ते तंत्रं क्षितितलमवातीतरदिदं। शिवशक्तिः कामः क्षितिरथरविः शीतकिरणः स्मरोहं सह शक्रस्तदनु च परामारहरयः अमीहृल्लेखाभिस्तिश्रुभि रवसानीषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम्। स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतै। शरीरं त्वं शंभो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघं अतःशेषः शेषीत्ययमुभयसाधारणतया स्थितः संबंधो वां समरसपरानन्दपरयो। मनस्त्वं यो मत्त्वं मरुदसि मरुत्सारथिरसै त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिन्मयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृषे। तवाग्नाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शंभुवन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने। विशुद्धौ ते शुद्धस्फटिक विशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणे विधूतान्तर्ध्वान्ता विलसति च कोरीव जगति।
समुन्मीलत् संवित् कमलमकरन्दैकरसिकं भजेहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पयैव। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। तटित्वन्तं शक्त्यातिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिनन्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। तवाधारे मूले सहसमयया लास्य परया नवात्मानामन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम्। సౌందర్యలహరిలోని 41 శ్లోకములు ప్రథమ భాగః ఆనందలహరి సమాప్తము। ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి। బై బై।